श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। स्वप्नावस्था सम्प्रति विचार्यमाणा वर्तते। तत्र स्वाप्नदृश्यानाम् अधिष्ठानं किम् इति प्रश्नः। तस्य उत्तरत्वेन पक्षद्वयम् आचार्यैरुपस्थापितम्। तत्र प्रथमः पक्षः मनोवच्छिन्नं जीवचैतन्यम् इति। मनोवच्छिन्नम् अन्तःकरणावच्छिन्नं जीवचैतन्यं स्वाप्नदृश्यानाम् अधिष्ठानम् इत्येकः पक्षः। अपरः पक्षः मूलाज्ञानावच्छिन्नं ब्रह्मचैतन्यम् इति। एवं पक्षद्वयम् इदानीम् उपस्थापितम्। अग्रे तृतीयोऽपि कश्चन पक्षः उपस्थाप्यते। तदग्रे पश्यामः, अग्रे द्रक्ष्यामः। तत्र अनयोः पक्षयोः कः पक्षः श्रेयान् इति पृष्टे सति मतभेदेन उभयोरपि पक्षयोः श्रेयस्त्वं वर्तते इत्येतदिदानीम् आचार्यैः प्रदर्श्यमाणो वर्तते। तत्र प्रथमः पक्षः कथं श्रेयो भवति, कथं श्रेयान् भवति मतभेदेन इत्येतदिदानीं प्रदर्श्यते। तत्र सहि कर्ता इति च जीवकर्तृत्वश्रुतेः आकाशादिप्रपञ्चवत् सर्वसाधारण्यापत्तेश्च न मूलाज्ञानावच्छिन्नं ब्रह्मचैतन्यम् अधिष्ठानम्। एतावत्पर्यन्तम् अस्माभिर्विचारितं पूर्वस्मिन्नवसरे। इदानीम् अग्रे गच्छामः। ननु जीवचैतन्यस्य अनावृतत्वेन सर्वदा भासमानत्वात् कथम् अधिष्ठानत्वम्। जीवचैतन्यं स्वाप्नदृश्यानाम् अधिष्ठानमित्युक्ते एवं चोद्यमवतरति। जीवचैतन्यस्य अनावृतत्वेन जीवचैतन्यम् अनावृतं भवति। तस्मादेव वयम् अस्माकं जीवत्वं प्रत्यक्षीकुर्मः। अहं जीवः इत्यस्माकम् अनुभवो वर्तते।
यदि जीवचैतन्यं प्रत्यक्षं न स्यात्, यदि जीवचैतन्यम् आवृतं स्यात् तर्हि अस्माकं जीवचैतन्यं प्रत्यक्षं न भवेत्। तस्मात् जीवचैतन्यम् अनावृतम् इत्येव सिद्धान्ते अभ्युपगमः। यत् अध्यासस्य अधिष्ठानं भवति तत् आवृतं भवेदिति नियमो वर्तते। अज्ञानेन आवृतमेव अध्यासस्य अधिष्ठानं भवितुमर्हति इति नियमो वर्तते। यत् आवृतं नास्ति तत् अध्यासस्य अधिष्ठानं भवितुं नार्हति इति सार्वत्रिकोऽयं नियमः। तत्र शुक्तिरजतस्थले विचार्यमाणे सति तत्र शुक्तिरजते शुक्तौ वस्तुतः अंशद्वयं वर्तते। इयं शुक्तिः यदा अध्यासः नास्ति तदा अस्माभिः कथं व्यवह्रियते, कथं ज्ञायते, इयं शुक्तिः इति ज्ञायते। तत्र वस्तुतः इदमंशो वर्तते, शुक्त्यंशः अपि वर्तते। इदम् इति एकः अंशः, शुक्तिः इति एकः अंशः। एवं तत्र अंशद्वयं वर्तते। तत्र शुक्त्यंशः आवृतो भवति, अज्ञानेन आवृतो भवति। किन्तु इदमंशः आवृतो न भवति। तस्मादेव इदं रजतम् इति अध्यासे इदमंशः भासते। यस्मात् इदमंशस्य आवृतत्वं नास्ति तस्मादेव इदमंशः अध्यासे भासमानस्तिष्ठति। तत्र संक्षेपशारीरककारैः एवं अंशद्वययोर्मध्ये भेदः क्रियते। यः आवृतः अंशः वर्तते सः अधिष्ठानम् इत्युच्यते। आवृतः अंशः अधिष्ठानम् इत्युच्यते। यः आवृतो नास्ति किन्तु अध्यासे भासमानः यः अंशः अस्ति सः अंशः आधारः इत्यभिहितस्तैः। आधारः अधिष्ठानम् इति अंशद्वययोः भेदः कृतो वर्तते। आवृतस्य अंशस्य अधिष्ठानम् इति संज्ञा, अनावृतस्य अध्यासे भासमानस्य अंशस्य आधारः इति संज्ञा कृतो वर्तते। इत्युक्ते शुक्तिरजत दृष्टान्ते शुक्त्यंशः अधिष्ठानं भवति, इदमंशः आधारः इत्युच्यते। तत्तु अन्यत्। तत्र इदानीं तत्सर्वम् अस्माकं न अपेक्षितं, किन्तु अग्रे क्वचित् अपेक्ष्येत। तस्मादधुना एव मया व्याख्यातं तत्। तत्रापि यः आवृतः अंशः अस्ति सः एव अध्यासस्य अधिष्ठानम् इत्युच्यते। तस्मात् यत् अधिष्ठानं भवेत्
तत् अज्ञानेन आवृतं स्यादिति नियमः अस्ति अध्यासविषये। किन्तु जीवचैतन्यं कदापि आवृतं नास्ति। स्वप्नावस्थायामपि जीवचैतन्यं भासमानमेव तिष्ठति। स्वप्नावस्थायामपि अहं जीवः इति अस्माकम् अनुभवो वर्तते। तस्मात् सर्वदा भासमानत्वात् अनावृतत्वेन जीवचैतन्यं सर्वदा भासमानं वर्तते। तस्मात् तस्य अधिष्ठानत्वं कथं भवितुमर्हति? जीवचैतन्यस्य अधिष्ठानत्वं कथं वक्तुं शक्यते इति चोद्यम्। तत्र सिद्धान्ती ब्रूते सत्यम् एतत् सत्यम् इति अर्धसम्मतिः। नाम जीवचैतन्यस्य सर्वदा भासमानत्वं केनचिदंशेन सत्यम्। तत्रापि स्वप्नाध्यासानुकूलव्यावहारिकसङ्घातभानविरोधि अवस्थाज्ञानाभ्युपगमात् स्वप्नदशायाञ्च अहं मनुष्यः इत्यादि प्रातीतिकसङ्घातान्तरभानाभ्युपगमात् यद्यपि जीवचैतन्यं केनचिदंशेन सर्वदा भासमानं तिष्ठति, तथापि तत्र अवस्थाज्ञानं नाम किञ्चिदज्ञानं स्वीक्रियते। स्वप्नावस्थायाः उपपादनार्थम् अवस्थाज्ञानम् इति किञ्चित् स्वीक्रियते। अवस्थाज्ञानम् इत्युक्ते मूलाज्ञानं न। मूलाज्ञानं ब्रह्मचैतन्यम् आवृणोति। मूलाज्ञानस्य कश्चन परिणामविशेषः यः ब्रह्मचैतन्यभिन्नं कञ्चित् विशेषं विशिष्टं चैतन्यम् आवृणोति, तादृशम् अज्ञानम् अवस्थाज्ञानम् इत्युच्यते। मूलाज्ञानात् भिन्नं मूलाज्ञानस्य परिणामरूपं किञ्चिदज्ञानम् अवस्थाज्ञानम् इत्युच्यते। इदम् अवस्थाज्ञानं व्यावहारिकसङ्घातम् आवृणोति। यद्यपि पूर्णतया जीवचैतन्यं नावृणोति, तथापि व्यावहारिकं सङ्घातम् आवृणोति। व्यावहारिकः सङ्घातः इत्युक्ते जाग्रद्दशायाम् अस्माभिः यः कार्यकरणसङ्घातः अनुभूयते सः व्यावहारिकसङ्घातः इत्युच्यते। देहेन्द्रियादीनां सङ्घातः। अयं सङ्घातः स्वप्नावस्थायाम् आवृतो भवति। तत् केन आव्रियते इति चेत् अवस्थाज्ञानविशेषेण आव्रियते इत्यभ्युपगमः। व्यावहारिकसङ्घातभानविरोधि अवस्थाज्ञानाभ्युपगमात्। स्वप्नावस्थायाम् ईदृशम् अवस्थाज्ञानं किञ्चित् अस्माभिरभ्युपगम्यते, अस्माभिः स्वीक्रियते। इदम् अवस्थाज्ञानं
स्वप्नाध्यासानुकूलं भवति। स्वप्नाध्यासानुकूल व्यावहारिक संघातभान विरोधि अवस्थाज्ञानम् तस्य अभ्युपगमः क्रियते। तेन जीवचैतन्यम् एकदेशेन आव्रियते, तत्र स्वाप्नदृश्याः अध्यस्यन्ते इत्यभ्युपगम्यते। यदि अत्र इदानीं किञ्चिदन्यच्चोद्यं भवितुमर्हति। यदि स्वप्नावस्थायां व्यावहारिकसङ्घातः आवृतस्तिष्ठति तर्हि स्वप्नावस्थायाम् अपि अस्माभिः अहं मनुष्यः इति कथम् अनुभूयते? इत्युक्ते संपर्के कश्चन क्लेशो वर्तते। इदानीं श्रोतुं शक्यते इति मन्ये। स्वप्नावस्थायाम् अपि अस्माभिः अहं मनुष्यः इति प्रायः अनुभूयते। कार्यकरणादिसङ्घाते अस्माकम् अभिमानः अपि स्वप्नावस्थायाम् अनुभूयते। यदि तत्र सङ्घातस्य भानं नास्ति, यदि तत्र व्यावहारिकसङ्घातस्य भानं नास्ति, तर्हि तत्र अहं मनुष्यः इति सङ्घातविशेषे अस्माकम् अभिमानः कथं भवितुमर्हति इति चोद्यम्। चोद्यम् अवगतमिति मन्ये। नावगतं वा? तत्र स्वप्नावस्थायाम् इदं सङ्घातम् आवृतम्, अयं सङ्घातः आवृतः। यदि अयं सङ्घातः आवृतः तर्हि स्वप्नावस्थायाम् अस्य भानं न स्यात्। किन्तु स्वप्नावस्थायाम् अस्माभिः सङ्घातः अनुभूयते, प्रायः अनुभूयते। अहं स्वामिनाथः इति अस्माकम् अनुभवः स्वप्नेपि स्यात्। सः स्वप्ने यः सङ्घातः अनुभूयते, यस्मिन् सङ्घाते अस्माकम् अभिमानः अनुभूयते, सः सङ्घातः यदि सः आवृतः तर्हि सः स्वप्ने कथं भासेत इति प्रश्नः। तत्र उत्तरमिदं, स्वप्ने यद्यपि अयं व्यावहारिकसङ्घातः नानुभूयते, तथापि तत्र अन्यः एव कश्चन सङ्घातः अध्यस्यते। प्रातिभासिकः कश्चन अन्यः सङ्घातः स्वप्ने अध्यस्यते, तस्यैव भानं स्वप्ने भवति, न तु अस्यैव शरीरस्य भानम् इति उत्तरम्। उत्तरं ज्ञायते चेत् प्रश्नः अवगन्तुं शक्यते। स्वप्नदशायां च
अहं मनुष्यः इत्यादि प्रातीतिक संघातांतर भानाभ्युपगमात्। तत्र अहं मनुष्यः इत्यादि प्रातीतिक संघातः, प्रातिभासिकः कश्चन संघातः, तस्य भानं स्वप्ने अभ्युपगम्यते। तस्मात् यद्यपि अयं संघातः स्वप्ने आवृतस्तिष्ठति, तथापि अहं मनुष्यः इत्यादयः अनुभवाः स्वप्ने उपपादयितुं शक्यन्ते इत्यभिप्रायः। शय्यायां स्वपिमीति शय्यान्तरभानवत्। यथा स्वप्ने कश्चन अहं शय्यायां स्वपिमि इति कस्यचित् अनुभवः भवितुमर्हति। यद्यपि इयं शय्या, यस्यां शय्यायाम् अस्माकं शरीरं तिष्ठति जाग्रदशायां, सा एव शय्या स्वप्ने न प्रतीयेत। कुतः इति चेत् तस्याः शय्यायाः अनुभवार्थम् अस्माकम् इन्द्रियाणि स्वप्नावस्थायां न सन्ति। स्वप्नावस्थायाम् इन्द्रियाणाम् अभावात् शय्यादीनां बाह्यानां विषयानां प्रतीतिः न भवितुमर्हति। तथैव अस्यापि शरीरस्य प्रतीतिः स्वप्नावस्थायां न भवति इत्यभिप्रायः। तर्हि यदि कश्चन स्वप्नावस्थायाम् एवम् अनुभवति, अहं शय्यायां स्वपिमि इति, तदा या शय्या स्वप्ने भासते सा शय्या इयमेव शय्या न भवितुमर्हति। यद्यपि वस्तुतः वयम् अस्यामेव शय्यायां स्मः, तथापि स्वप्ने यः शय्या प्रतीयते सा शय्या अन्या एव स्यात्। तथैव स्वप्ने यः शरीरः प्रतीयते, यत् शरीरं प्रतीयते, तत् शरीरम् अपि अन्यदेव शरीरं स्यात्, अन्यः एव संघातः स्यादित्यभिप्रायः। शय्यायां स्वपिमीति शय्यान्तरभानवत्। यथा स्वप्ने शय्यान्तरं भासते, अन्या शय्या भासते, तथैव स्वप्ने अन्यत् शरीरम्, अन्यः संघातोऽपि भासते इत्यभिप्रायः। भानसामग्र्यभावश्च तुल्यः एव। भानसामग्र्यभावः इत्युक्ते शय्यायां भानस्य या सामग्री वर्तते, इन्द्रियादिरूपा सामग्री, तत्र इन्द्रियाणि न सन्ति, तस्मात् शय्या न भासते। तथैव अयं संघातोऽपि न भासते। कुतः? अस्य संघातस्यापि भानस्य सामग्री तत्र नास्ति। सामग्री इत्युक्ते करणसमुदायः। यस्य कस्यचित् विषयस्य भाने यानि करणानि अपेक्षितानि सन्ति, तान्येव सामग्री इत्युच्यते। वस्तुतः अत्र इन्द्रियाणि विवक्षितानि सन्ति। भानसामग्री इत्युक्ते इन्द्रियाणि इत्यभिप्रायः। अत्र इन्द्रियं विना बाह्यानां विषयाणां भानं न भवति। तस्मात् शय्यायाः भानं न भवति। तथैव संघातस्यापि भानं न स्यात्। तस्मात् तत्र यः संघातः अनुभूयते, सः संघातः
अस्मात् सङ्घातात् भिन्नः प्रातीतिकः कश्चन अन्य एव सङ्घातः इत्यभिप्रायः। तस्मात् अयं सङ्घातः स्वप्ने आवृतस्तिष्ठति इति वचने कोऽपि दोषः नास्ति। अहं मनुष्यः इत्यादि व्यावहारिकसङ्घातज्ञानस्य प्रमाणाजन्यत्वात् कथम् अज्ञाननिवर्तकता। इदानीम् अन्यः कश्चन प्रश्नः। अज्ञानं कदा निवर्तते? अज्ञानं कदा निवर्तते इति चेत् यदा अज्ञानस्य विषयस्य ज्ञानं भवति तदा अज्ञानं निवर्तते। अज्ञानं यं विषयम् आवृणोति तस्य विषयस्य प्रामाणिकं ज्ञानं यदा भवति तदा तत् अज्ञानं निवर्तते इति वक्तुं शक्यते। यथा रज्ज्वज्ञानम् इत्यस्ति। रज्ज्वज्ञानं रज्जुविषयकम् अज्ञानं रज्ज्वज्ञानम् इत्युच्यते। अज्ञानस्य विषयः रज्जुः। तत् रज्ज्वज्ञानं कदा निवर्तते? यदा रज्जुविषयकं प्रमाणजन्यं ज्ञानं भवति। रज्जुविषयकं प्रमाणजन्यं प्रामाणिकं ज्ञानं भवति तदा रज्ज्वज्ञानं निवर्तते इति वक्तुं शक्यते। यदा रज्ज्वज्ञानं निवर्तते तदा एव रज्जौ आरोपितः सर्पोऽपि निवर्तते। अज्ञाने निवृत्ते सत्येव तत्र आरोपितं तत्र अध्यस्तम् अपि निवर्तेत। अध्यासस्यापि निवृत्तिः स्यात् इति नियमः। किन्तु अत्र यदा कश्चन सुप्तः जागर्ति तदा तस्य अहं मनुष्यः इति जाग्रदनुभवो भवति। जाग्रदवस्था निष्ठः अयम् अनुभवो भवति, अहं मनुष्यः इति। किन्तु अयम् अनुभवः अहं मनुष्यः इति जाग्रत्काले यः अनुभवो भवति सः अनुभवः प्रामाणिकः वा इति चेत् प्रामाणिकः नास्ति। अहं मनुष्यः इत्यनुभवः अपि प्रमाणजन्यः नास्ति। तस्मादेव सः अनुभवः भ्रमः इत्यस्माभिरुच्यते। अहं मनुष्यः इति भ्रमः इति अस्माभिरभ्युपगम्यते खलु। तस्मात् जाग्रद्दशायाम् अहं मनुष्यः इति यो अनुभवः भवति, यः अनुभवः भवति सः प्रामाणिकः प्रमाणजन्यः इति वक्तुं न शक्यते। एवं सति सः अनुभवः स्वप्नस्य कारणभूतम् अवस्थाज्ञानं कथं निवारयेत् इति प्रश्नः उदेति। यदा जाग्रदवस्थायाम् अहं मनुष्यः इति अस्माकम् अनुभवो भवति तदा अवस्थाज्ञानं निवर्तते इति अस्माभिर्वक्तव्यं भवति। अन्यथा स्वप्नस्य एव निवृत्तिर्न स्यात्। यावत्पर्यन्तं
स्वप्नस्य कारणभूतस्य अवस्थाज्ञानस्य निवृत्तिर्न भवति तावत्पर्यन्तं स्वप्नस्यापि निवृत्तिर्न स्यात्। स्वप्नस्य निवृत्तिः स्वप्नस्य कारणभूतस्य अवस्थाज्ञानस्य निवृत्तिः कदा भवति इति चेत् यदा वयं जागृमः तदा तस्य निवृत्तिर्भवति। इत्युक्ते अस्माकं जागृदवस्थायां यदा अहं मनुष्यः इति अस्य कार्यकरणसङ्घातस्य अनुभवो भवति तदा अवस्थाज्ञानस्य निवृत्तिर्भवति इति वक्तव्यं भवति। किन्तु अहं मनुष्यः इति यः प्रत्ययो वर्तते सः प्रत्ययः प्रमाणजन्यः न। यदि सः प्रमाणजन्यो न भवति तर्हि कथं तेन अज्ञानं निवर्तेत इति चोद्यम्। इत्युक्ते अवस्थाज्ञानं कथं निवर्तेत इति चोद्यम्। ननु अहं मनुष्यः इत्यादि व्यावहारिकसङ्घातज्ञानस्य अहं मनुष्यः इति व्यावहारिकसङ्घातज्ञानं भवति। तेन ज्ञानेन अवस्थाज्ञानं निवर्तते इत्यस्माकम् इति सिद्धान्तिनः अभ्युपगमः। तत्र एतदपि ज्ञातव्यम्, व्यावहारिकसङ्घातः एव अवस्थाज्ञानेन आवृतो भवति इत्युक्तमासीत्। तस्मात् एवमवगन्तव्यम्, व्यावहारिकसङ्घातावच्छिन्नं जीवचैतन्यं स्वाप्नदृश्यानाम् अधिष्ठानम् इति। व्यावहारिकसङ्घातावच्छिन्नं जीवचैतन्यं स्वाप्नदृश्यानाम् अधिष्ठानम् इत्यवगन्तुं शक्यते। तस्य अभिप्रायः सामान्येन जीवचैतन्यं स्वाप्नदृश्यानाम् अधिष्ठानं न भवति। यथा तत्र शुक्तिरजतस्थले अपि वस्तुतः रजतस्य अधिष्ठानं किम् इत्युच्यते इति चेत् तत्र पूर्वं मया उक्तं कश्चन शुक्त्यंशः वर्तते, इदमंशः वर्तते इति। तत्र इदमंशावच्छेदेन तत्र शुक्तौ यत् चैतन्यं वर्तते, शुक्त्यवच्छिन्नं चैतन्यं, तत् चैतन्यं रजतस्य अधिष्ठानं भवति। शुक्तिरेव अधिष्ठानं भवति इति अस्माभिर्नाभ्युपगम्यते। कुतः इति चेत् अध्यासस्य अधिष्ठानं सर्वत्र चैतन्यमेव स्यात्। सर्वत्र चैतन्यम् एव अध्यासस्य अधिष्ठानं भवति, भ्रमस्य अधिष्ठानं भवति वस्तुतः। तत्कस्मादित्युक्ते अज्ञानस्य विषयत्वं चैतन्ये एव वर्तते इत्यस्माकम् अभ्युपगमः। जडः कश्चन विषयः अज्ञानस्य विषयो भवितुं नार्हति। अज्ञानस्य विषयः कः इत्युक्ते चैतन्यम् एव इति सिद्धान्ते अभ्युपगम्यते। यदि अज्ञानस्य विषयः चैतन्यम् एव भवति तर्हि अधिष्ठानम् अपि चैतन्यमेव भवितुमर्हति।
एवं खलु यः अज्ञानस्य विषयो भवति सः एव अज्ञानेन आव्रियते। यः अज्ञानस्य विषयो भवति सः अज्ञानेन आव्रियते। यः अज्ञानेन आव्रियते सः एव अज्ञानस्य अधिष्ठानं भवितुमर्हति। एवं चेत् अज्ञानस्य न कस्यचित् अध्यासस्य अधिष्ठानं चैतन्यमेव भवितुमर्हति। एवं सति शुक्तिः प्रायः सामान्यतया वयं वदामः शुक्तिः रजतस्य अधिष्ठानमिति, शुक्तौ रजतम् अध्यस्तम् इति सामान्येन वयं वदामः, किन्तु वस्तुतः तथा नास्ति। वस्तुतः शुक्तिः रजतस्य अधिष्ठानं न भवति। शुक्तौ रजतम् अध्यस्तम् इत्येतन्न। वस्तुतः रजतं कुत्र अध्यस्तम् इत्युक्ते रजतं चैतन्ये अध्यस्तं वर्तते। कस्मिन् चैतन्ये इति चेत् तत्र शुक्त्यवच्छिन्ने चैतन्ये इति वक्तव्यं भवति, न तु चैतन्यसामान्ये, किन्तु शुक्त्यवच्छिन्ने चैतन्ये रजतम् अध्यस्तं वर्तते इति सिद्धान्ते वदामः। तत्र अंशद्वयम् अस्ति खलु, इदमंशः शुक्त्यंशः इति। तत्र चैतन्यम् अंशद्वयेन अवच्छिद्यते। अंशद्वयम् अपि चैतन्यस्य अवच्छेदकं भवति। तस्मात् शुक्त्यवच्छिन्नं चैतन्यं, शुक्त्यंशावच्छिन्नं चैतन्यं, रजत न रजत इदमंशावच्छिन्नं चैतन्यम् इति अवच्छेदकभेदेन चैतन्यं द्विधा भवति। तत्र यद्यपि वस्तुतः एकमेव चैतन्यं, तथापि अवच्छेदकभेदेन चैतन्यं द्विविधं भवति एकस्मिन्नेव स्थले। तत्र शुक्त्यवच्छिन्नं चैतन्यं रजतस्य अधिष्ठानम् इति अस्माभिरभ्युपगम्यते, न तु इदमंशावच्छिन्नं चैतन्यम्। इदमंशावच्छिन्नं चैतन्यं रजतस्य अधिष्ठानं न भवति, किन्तु शुक्त्यंशावच्छिन्नं चैतन्यं रजतस्य अधिष्ठानं भवति इति तत्र वदामः। तथैव अत्रापि स्वप्नावस्थायाम् अपि पूर्वमेव अस्माभिर्दृष्टं चैतन्यम् अधिष्ठानमिति। तत्र अधिष्ठानं किम् इत्यत्र पक्षद्वयम् उपस्थापितमासीत्। एकः पक्षः जीवचैतन्यम् अधिष्ठानमिति, तत्रापि चैतन्यमेव अधिष्ठानम्। अपरं ब्रह्मचैतन्यम् अधिष्ठानमिति, तत्रापि चैतन्यमेव। तत्र कीदृशं जीवचैतन्यम् अधिष्ठानं भवति इति चेत् तस्य चैतन्यस्य जीवचैतन्यस्यापि कश्चन अवच्छेदविशेषः अस्ति, अवच्छेदकविशेषः अस्ति। सः अवच्छेदकविशेषः कः इत्युक्ते व्यावहारिकसङ्घातः। तस्य अभिप्रायः व्यावहारिकसङ्घातावच्छिन्नं यज्जीवचैतन्यं वर्तते तत् जीवचैतन्यं, तादृशं जीवचैतन्यं स्वप्नाध्यासस्य अधिष्ठानम् इति। तस्मादेव मया उक्तम् अवस्थाज्ञानं जीवचैतन्यं पूर्णतया नावृणोति, किन्तु व्यावहारिकसङ्घातावच्छिन्नं जीवचैतन्यम् आवृणोति। तदेव तत्र अभिप्रेतं वर्तते। यदा आचार्यः ब्रूते व्यावहारिकसङ्घातभानविरोधी इति,
व्यावहारिकसङ्घातभानविरोधी इत्युक्ते तत् व्यावहारिकसङ्घातावच्छिन्नं जीवचैतन्यम् आवृणोति इत्यभिप्रायः। व्यावहारिकसङ्घातावच्छिन्नं जीवचैतन्यम् अवस्था अज्ञानम् आवृणोति इत्यायाति। तस्मात् व्यावहारिकसङ्घातावच्छिन्नं यज्जीवचैतन्यं वर्तते तत् स्वाप्नाध्यासस्य अधिष्ठानं भवति इति आशयः। यत् तदेव जीवचैतन्यस्य स्वाप्नाध्यासस्य अधिष्ठानं, तर्हि तस्य अध्यासस्य निवृत्तिः कथं स्यात् इत्युक्ते तत्र अध्यासस्य निवृत्त्यर्थम् अवस्थाज्ञानस्य निवृत्तिर्वक्तव्या भवति। अवस्थाज्ञानस्य निवृत्तिरपि कथं स्यादिति चेत् अवस्थाज्ञानस्य यः विषयो वर्तते, कः विषयः इति चेत् व्यावहारिकसङ्घातावच्छिन्नं यज्जीवचैतन्यं वर्तते तत् अवस्थाज्ञानस्य विषयो भवति। तस्य ज्ञानम् अपेक्षितम्। व्यावहारिकसङ्घातावच्छिन्नस्य चैतन्यस्य भानम् अपेक्षितं वर्तते। तत् भानं कथं भवति इति चेत् व्यावहारिकसङ्घातस्य ज्ञानेन भवति। व्यावहारिकसङ्घातज्ञानेन व्यावहारिकसङ्घातावच्छिन्नं यज्जीवचैतन्यं वर्तते तस्य भानं भवति। तस्य अज्ञानं निवर्तते। व्यावहारिकसङ्घातज्ञानं यदा भवति जाग्रद्दशायां तदा अवस्थाज्ञानं निवर्तते इति अस्माकम् अभ्युपगमः। किन्तु तत्र चोद्यमिदं व्यावहारिकसङ्घातज्ञानस्य प्रमाणाजन्यत्वात् व्यावहारिकसङ्घातज्ञानं प्रमाणजन्यं न भवति। कुतः? सोऽपि भ्रमः इत्येव अस्माकम् अभ्युपगमः। अहं मनुष्यः इति व्यवहारदशायामपि यज्ञानमुदेति सोऽपि भ्रमः इत्येव अस्माभिरभ्युपगम्यते इति चेत् तदपि ज्ञानं प्रमाणजन्यं न भवति। तस्मात् कथं तस्य अज्ञाननिवर्तकता व्यावहारिकसङ्घातज्ञानस्य अवस्थाज्ञाननिवर्तकता कथं भवति इति प्रश्नः। तत्र उत्तरम् अवस्थान्तरान्यथानुपपत्त्या न, उत्तरं न, अयं पूर्वपक्षः एव। यदि तत्र प्रायः कश्चन एवं समाधानं ब्रूयात्, यदा अवस्थान्तरं प्राप्यते तदा अवस्थाज्ञानं निवर्तते इति। अन्यथा अवस्थान्तरप्राप्तिः उपपादयितुं न शक्यते इति अवस्थान्तर अनुपपत्या अवस्थाज्ञाननिवृत्तिः भवति इति फलबलादभ्युपगन्तव्यं भवति इति कश्चन ब्रूयात्, कश्चन एकदेशी ब्रूयात्। इत्युक्ते यद्यपि अहं मनुष्यः इति व्यावहारिकसङ्घातस्य ज्ञानं प्रमाणजन्यं न भवति,
तथापि तज्ज्ञानम् अज्ञानं निवर्तयति इति अभ्युपगन्तव्यं भवति। तत्र किं प्रमाणम् इति चेत् अवस्थान्तर अनुपपत्तिरेव तत्र प्रमाणम् इति। इत्युक्ते यदि तत् ज्ञानम् अज्ञानं निवर्तयति इति न अभ्युपगम्यते तर्हि अवस्थान्तरस्य अनुभवः एव न सम्भवति। तस्मात् अवस्थान्तर अनुभवस्य उपपादनार्थम् अस्माभिः तादृशं ज्ञानम् अपि अवस्थाज्ञानं निवर्तयति इति अभ्युपगन्तव्यं भवति इति एकदेशी ब्रूते इति मन्यामहे। तत्र पूर्वपक्षी पुनरपि ब्रूते यदि तथा अभ्युपगम्यते तर्हि सुषुप्तौ अपि तथा कल्पनीयं स्यात्। पंक्तिर्द्रष्टव्या। अवस्थान्तरान्यथानुपपत्त्या। अन्यथानुपपत्तिः इत्युक्ते अर्थापत्ति प्रमाणम्। अर्थापत्ति प्रमाणेन तथा कल्प्यते इति। अवस्थान्तरान्यथानुपपत्त्या तत्कल्पने इत्युक्ते यदि अवस्थान्तरं न उपपद्यते इति तत्कल्प्यते। तत्कल्प्यते इत्युक्ते व्यावहारिकसङ्घातस्य ज्ञानं यद्यपि प्रमाणजन्यं न भवति तथापि तत् अवस्थाज्ञानं निवर्तयति इति कल्प्यते इति चेत् तर्हि सुषुप्तौ अपि स्वप्नबाधकज्ञानम् आस्थीयेत। तर्हि सुषुप्तौ अपि स्वप्नबाधकं ज्ञानं स्वीकार्यं स्यात्। आस्थीयेत स्वीकार्यं भवेत्। किन्तु सुषुप्तौ किमपि ज्ञानं नास्ति इति अपसिद्धान्तः आयाति। यदि अवस्थान्तरानुपपत्त्या किञ्चित् ज्ञानम् अवस्थाज्ञानं निवर्तयति इति कल्प्यते चेत् सुषुप्त्यवस्थायाः सिद्ध्यर्थम् अपि स्वप्नावस्थायाः कारणभूतायाः स्वप्नावस्थायाः कारणभूतस्य अवस्थाज्ञानस्य निवृत्त्यर्थं किञ्चित् ज्ञानं कल्पनीयं भवेत् तत्रापि। अन्यथा कश्चन स्वप्नात् सुषुप्तिं गच्छति इति उपपादयितुं न शक्यते इत्यभिप्रायः। किन्तु सुषुप्तौ ज्ञानम् अङ्गीकर्तुं न शक्यते। यदि सुषुप्तौ किञ्चित् ज्ञानम् अङ्गीक्रियते चेत् तत्र सिद्धान्तहानिः स्यात्। तच्च अनिष्टम्। तद् अनिष्टम्। सुषुप्तौ ज्ञानकल्पनम् अनिष्टम्। कुतः अनिष्टम् इति चेत् जाग्रत्वापत्तेः इति चेत् यदि सुषुप्तौ ज्ञानं कल्प्येत तर्हि सा सुषुप्त्यवस्था न स्यात्, सा जागृदवस्था एव स्यात्। जाग्रत्वापत्तेरिति चेत् एवं पूर्वपक्षः। इदानीं सिद्धान्ती उत्तरं ब्रूते। साध्ववोचः त्वं साध्ववोचः त्वया यदुक्तं तत्साधु इति अर्धसम्मतिः। स्वप्नावस्थाज्ञानस्य एव अन्तःकरणलयसहितस्य सुषुप्तिरूपत्वात् न तत्र तद्बाधः। अत्र साध्ववोचः इत्यनेन किं विवक्षितमिति चेत्
अवस्थान्तरानुपपत्या इत्युक्ते जागृदवस्था अन्यथानुपपत्या अस्माभिः तादृशं ज्ञानम् अवस्थाज्ञानं निवर्तयति इत्येतत् अभ्युपगम्यते। तत् सत्यम्। यदि जाग्रदवस्थायाम् अहं मनुष्यः इति संघातस्य यज्ञानं भवति तत् अवस्थाज्ञानं न निवर्तयति तर्हि जाग्रदवस्था न अनुभवितुं शक्यते। तस्मात् अन्यथानुपपत्या अर्थापत्या तादृशं ज्ञानम् अवस्थाज्ञानं निवर्तयति इति कल्पनीयं भवति इत्येतत् सत्यम् इत्यभिप्रायः। एवं चेत् सुषुप्तेः का गतिः? सुषुप्तौ अपि ज्ञानं भवति वा, ज्ञानं कल्पनीयं वा इति चेत् तथा नास्ति। तत्र समाधानं ब्रूते। सुषुप्तावस्था इत्युक्ते तत्र अवस्थाज्ञानं न नश्यति। यदि कश्चन स्वप्नावस्थायाः सुषुप्तिं गच्छति तदा तत्र अवस्थाज्ञानं न नश्यति। यदा सः जाग्रदवस्थां प्राप्नोति तदा अवस्थाज्ञानं नश्यति इत्यभ्युपगम्यते। किन्तु यदा सः सुषुप्तिं गच्छति तदा तदेव अवस्थाज्ञानं तिष्ठति। यत् अवस्थाज्ञानं स्वप्नावस्थां प्रयोजयति तदेव अवस्थाज्ञानं स्वाप्नविषयं विना यदा तिष्ठति तदा सुषुप्तिरित्युच्यते इति समाधानं। तस्मात् सुषुप्तिप्राप्त्यर्थं किञ्चित् ज्ञानं न अपेक्षितम् इत्यभिप्रायः। स्वप्नावस्थाज्ञानस्य एव स्वप्नावस्था अज्ञानम् इत्युक्ते स्वप्नावस्था प्रयोजकं यदज्ञानं वर्तते अवस्थाज्ञानं तदेव अन्तःकरणलयसहितस्य अवस्थाज्ञानं यदा अन्तःकरणलयसहितं तिष्ठति तदा सुषुप्तिरूपत्वात् तस्य एव सुषुप्तित्वम् उच्यते। तस्मात् न तत्र तद्बाधः। तस्मात् तत्र तद्बाधः इत्युक्ते स्वाप्नदृश्यानां बाधः तत्र नास्ति वस्तुतः। स्वाप्नदृश्यानां बाधः सुषुप्तिं न प्रयोजयति। तत्र अन्तःकरणस्य लयो भवति तदा अवस्थाज्ञानं तथैव तिष्ठति। तस्मात् सुषुप्तिप्राप्त्यर्थं स्वप्नावस्थाज्ञानस्य नाशः न अपेक्ष्यते। तस्मात् तत्र ज्ञानस्य कल्पनं न अपेक्षितं भवति इत्यभिप्रायः। तस्मात् अवस्थान्तरानुपपत्या तादृशस्य ज्ञानस्य अवस्थाज्ञान नाश निवर्तकत्वाभ्युपगमे कोऽपि दोषः नास्ति इत्यभिप्रायः। जागरणे तु मिथ्यैव स्वप्नो भात् इत्यनुभवात् अहम् इति ज्ञानस्य प्रमाणाजन्यत्वेपि यथार्थत्वात् शरीरादिज्ञानस्य च प्रमाणजन्यत्वात् अवस्थाज्ञानविरोधित्वम् अनुभवसिद्धम्। जागरणे तु सुषुप्तौ तथा नास्ति, किन्तु जागरणे
तस्माद् वैलक्षण्यं वर्तते। कीदृशं वैलक्षण्यम् इत्युक्ते तत्र यदा जागरणं प्राप्नुमः, जागृदवस्थां प्राप्नुमः, तदा मिथ्यैव स्वप्नः अभात् इत्यस्माकम् अनुभवो वर्तते। मिथ्यैव स्वप्नम् अभात् इत्यस्माकम् अनुभवः भवति। इत्यनुभवात् अयम् अनुभवः स्वप्नस्य बाधः भवति इत्यत्र अयम् अनुभवः प्रमाणं भवति। स्वप्नस्य अज्ञानस्य च बाधः भवति इत्यत्र अयम् अनुभवः प्रमाणो भवति। अहम् इति ज्ञानस्य प्रमाणाजन्यत्वे अपि यथार्थत्वात् यद्यपि अहं मनुष्यः इत्यनुभवः प्रमाणजन्यः न भवति, अहं मनुष्यः इत्यनुभवः प्रमाणजन्यः इत्यस्माभिर्नाभ्युपगम्यते, तथापि सः अनुभवः अयथार्थः इति वक्तुं न शक्यते। अयथार्थः इत्युक्ते वस्तुतः अयथार्थः एव, किन्तु व्यवहारदृष्ट्या अयथार्थो न भवति। व्यावहारिकदृष्ट्या अहं मनुष्यः इति प्रत्ययः अयथार्थः इति वक्तुं न शक्यते। यथा यदि अहं सिंहः इति वदामि चेत् तत् सः अयथार्थो भवति व्यवहारदृष्ट्या, किन्तु अहं मनुष्यः इति वदामि चेत् व्यावहारिकदृष्ट्या तस्य अयथार्थत्वं नास्ति इत्यभिप्रायः। प्रमाणाजन्यत्वे अपि यथार्थत्वात् यद्यपि अहं मनुष्यः इति ज्ञानं प्रमाणजन्यं न भवति, तथापि व्यवहारदृष्ट्या अयथार्थत्वं नास्ति इत्युक्ते प्रातिभासिकत्वं नास्ति इत्यभिप्रायः। यावत् ब्रह्मज्ञानम् अहं मनुष्यः इति ज्ञानस्य यथार्थत्वं वक्तुं शक्यते। शरीरादिज्ञानस्य च प्रमाणजन्यत्वात् अपि च शरीरादिज्ञानं शरीरादीनां यज्ञानं वर्तते तज्ज्ञानं प्रमाणजन्यम् इन्द्रियजन्यमेव भवति। मम शरीरं वर्तते इत्येतत्तु इन्द्रियैः प्रत्यक्षीक्रियते, स्पृष्ट्वा ज्ञातुं शक्यते मम शरीरम् अस्ति इति। तस्मात् तत् प्रमाणजन्यं भवति। स्प्रष्टुं द्रष्टुं च शक्नुमः अस्माकं शरीरम् इति शरीरादिज्ञानस्य प्रमाणजन्यत्वात् अवस्थाज्ञानविरोधित्वम् अनुभवसिद्धम्। तस्मात् तस्य अवस्थाज्ञानविरोधित्वम् अनुभवसिद्धं वर्तते। विशेषाज्ञानं तु न प्रमाणजन्यवृत्तिमन्तरेण निवर्तते, किन्तु विशेषाज्ञानं अत्र किम् अभ्युपगतम् इत्युक्ते अवस्थाज्ञानं प्रमाण अजन्यादपि प्रमाणाजन्येनापि ज्ञानेन निवर्तते इति अभ्युपगतं वर्तते। अवस्थाज्ञानं प्रमाणजन्यज्ञानं विना अपि केनचित् ज्ञानेन निवर्तते इति यद्यपि अभ्युपगतं भवति, तथापि विशेषाज्ञानम् अत्र विशेषाज्ञानम् इत्यनेन ब्रह्मज्ञानं विवक्षितम् इत्यवगन्तुं शक्यते। ब्रह्मज्ञानं नाम मूलाज्ञानम् एव विवक्षितम् इति एकः पक्षः वस्तुतः। अन्योपि पक्षः वर्तते, तत् मया न विचार्यते इदानीम्। अस्माभिः
विशेषाज्ञानम् इत्युक्ते मूलाज्ञानं ब्रह्माज्ञानम् इत्येव अभ्युपगन्तुं शक्यते। विशेषाज्ञानं तु न प्रमाणजन्यवृत्तिम् अन्तरेण निवर्तते। यद्यपि अवस्थाज्ञानं प्रमाणजन्यवृत्तिम् अन्तरेणापि निवर्तते, किन्तु विशेषाज्ञानं मूलाज्ञानं प्रमाणजन्यं विशेषाज्ञानम् इत्यस्य व्याख्यानं परिपूर्णचिदानन्दरूपाखण्डार्थगोचर अज्ञानम् इति एकं व्याख्यानं वर्तते। मूलाज्ञानम् इत्यभिप्रायः। परिपूर्ण स्वरूप अज्ञानं, तादृशम् अज्ञानं प्रमाणजन्यवृत्तिम् अन्तरेण न निवर्तते। तस्मात् तस्य निवृत्त्यर्थं ब्रह्मज्ञानम् अपेक्षितम् इत्येवाभिप्रायः। इदानीं स्थापयामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः।